ఓం శ్రీమాత్రే నమః. అందరికీ నమస్కారం. అష్టలక్ష్ముల గాయత్రి మంత్రాలు. ఈ అష్టలక్ష్ముల గాయత్రి మంత్రాలు ఎవరైతే నిత్యం పఠిస్తారో వారికి సంతోషం, ఆరోగ్యం, ధనాభివృద్ధి కలుగుతాయి. ఈ గాయత్రి మంత్రాలను ప్రాతకాలంలోని, సాయం సంధ్యా వేళల్లో పఠించడం వల్ల మంచి ఫలితాలను పొందవచ్చు. అతి శీఘ్రంగా లక్ష్మీ అనుగ్రహం కలగాలంటే అష్టలక్ష్ముల మంత్రాలను భక్తి శ్రద్ధలతో పఠిస్తే విజయం తథ్యం. ఓం శ్రీమాత్రే నమః. ఓం మహాలక్ష్మై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం సస్యరూపాయై విద్మహే ధాన్యదాయిన్యై ధీమహి తన్నో ధాన్యః ప్రచోదయాత్. ఓం ధైర్యరూపిణ్యై విద్మహే శౌర్యనార్యై చ ధీమహి తన్నో ధైర్య ప్రచోదయాత్. ఓం రాజ్యదాయై చ విద్మహే రమణీయై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం ప్రజాపాలిన్యై చ విద్మహే సర్వమాత్రే చ ధీమహి తన్నో సంతు ప్రచోదయాత్. ఓం జయరూపిణ్యై చ విద్మహే విజయదాయీ చ ధీమహి తన్నో జయ ప్రచోదయాత్. ఓం వాణీరూపిణ్యై చ విద్మహే జ్ఞానదాయిన్యై చ ధీమహి తన్నో విద్యా ప్రచోదయాత్. ఓం ధనదాయై చ విద్మహే వసురూపిణ్యై చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్. ఓం మహాలక్ష్మై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం సస్యరూపాయై విద్మహే ధాన్యదాయిన్యై ధీమహి తన్నో ధాన్యః ప్రచోదయాత్. ఓం ధైర్యరూపిణ్యై విద్మహే శౌర్యనార్యై చ ధీమహి తన్నో ధైర్య ప్రచోదయాత్. ఓం రాజ్యదాయై చ విద్మహే రమణీయై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం ప్రజాపాలిన్యై చ విద్మహే సర్వమాత్రే చ ధీమహి తన్నో సంతు ప్రచోదయాత్. ఓం జయరూపిణ్యై చ విద్మహే విజయదాయీ చ ధీమహి తన్నో జయ ప్రచోదయాత్. ఓం వాణీరూపిణ్యై చ విద్మహే జ్ఞానదాయిన్యై చ ధీమహి తన్నో విద్యా ప్రచోదయాత్. ఓం ధనదాయై చ విద్మహే వసురూపిణ్యై చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్. ఓం మహాలక్ష్మై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం సస్యరూపాయై విద్మహే ధాన్యదాయిన్యై ధీమహి తన్నో ధాన్యః ప్రచోదయాత్. ఓం
धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यप्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यप्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यप्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि
तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे
रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ
महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु
प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि
तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे
ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सस्यरूपायै विद्महे धान्यदायिन्यै धीमहि तन्नो धान्यः प्रचोदयात्। ॐ धैर्यरूपिण्यै विद्महे शौर्यनार्यै च धीमहि तन्नो धैर्यः प्रचोदयात्। ॐ
राज्यदायै च विद्महे रमणीयै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ प्रजापालिन्यै च विद्महे सर्वमात्रे च धीमहि तन्नो सन्तु प्रचोदयात्। ॐ जयरूपिण्यै च विद्महे विजयदायी च धीमहि तन्नो जय प्रचोदयात्। ॐ वाणीरूपिण्यै च विद्महे ज्ञानदायिन्यै च धीमहि तन्नो विद्या प्रचोदयात्। ॐ धनदायै च विद्महे वसुरूपिण्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।